When the क्षणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता मुरारेः प्रेमत्र पाप्रणि हितानि गतागतानि माला दृश्योर्मधुकरीव महोत्पले सा मे श्रियं दिशतु सागरसम्भवा मधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमेषमनन्दतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्ये भवेन्मम भुजङ्गसयाङ्गना ह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कैटभारे धारा धाराधरे स्फुरति या तटिदङ्गने वा मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवन प्राप्तं पदं प्रथमतः खलु यत्प्रभावा मय्यापते मय्यापतेह मन्धरमीक्षणार्थम् मन्दालसञ्च मकरालय कन्य विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निशीदतु मैक्षणमीक्षणार्थम् इन्दीवरो ष्टा विशिष्टमतयोऽपि ययादया दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टा पुष्टिं कृषिष्टमम पुष्करविष्टराय दद्यादयानुपवनो द्रविणोस्तरु श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवा सख्यै नमोऽस्तु सतपत्रनिकेतनायै पुष्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाणीकनिभाननानै नमोऽस्तु दुग्धोदधिजन्म नमोस्तु सोमामृतसोदराय नमोस्तु वल्लभायै। नमोस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिका नमोऽस्तु देवादिदयापराय नमोस्तु सारंगयुधवल्लभायै देवा नमोस्तु सारंग देव्यै भृगुनन्दनायै नमोस्तु, नमोस्तु विष्णोरुरसिस्थितायै लक्ष्मै कमलालयाय नमोस्तु दामोदरवल्लभाय नमोस्तु कान्त्यै कमलेक्षणाय नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरर्चिताय नमोस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरु न्दनानि दुरितो मामेव मातरनि सङ्कलयन्तु नान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थ संतनोति वचनाङ्गमानसै त्वा मुरारि सरसिजनिलये सरोजहस्ते धवळतमां सुखगन्धमाल्यशोभि भगवति हरिवल्लभे मनोज्ञे प्रसीद मह्यम् दिग्घस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गिम् प्रातर्नमामि जगतां जननीम शेषा लोकाधिनाथगृहिणीमृताभिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकया माम किञ्चना प्रथमं पात्रमकृत्रिमुं दयाय स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभावितासयाः सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितम् त्रिसन्ध्यं यः पटे नित्यं स कुबेरसमो भवेत् वन्दे वन्दारु वन्दारुमन्दारमिन्दिरनन्दकन्दलम् अमन्दानन्दसन्दोह वन्द भूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुहुर्विदधती वदने मुरारे प्रेमत्र पाप्रणि हितानि गतागतानि माला दृश्योर्मधुकरीव महोत्पले सा मे श्रियं दिशतु सागरसम्भवा मधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिमेषमनन्दतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्ये भवेन्मम भुजङ्गसयाङ्ग ह्वन्तरे मधुजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला म्बुदाळि ललितोरसिकैटभारे धाराधरे स्फुरति या तटिदङ्गने वा मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवन प्राप्तं पदं प्रथमतः खलु यत्प्रभावा माङ्गल्यभाजिमधुमाधिनिमन्मधेन मय्यापते तदिह मन्धरमीक्षणार्थम् विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निशीदतु मै क्षणमीक्षणार्थम् इन्दीवरो ष्टा विशिष्टमतयोऽपि अयादयाध दृष्ट्या त्रिविष्टपपधं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलादरदीप्तिरिष्टा पुष्टिं कृषिष्ट पुष्करविष्टरा द्यादयानुपवनो द्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गसि चौविशन्ने दुष्कर्मघर्ममपनीयचिराय दूरम् गीतेवतेति गरुड्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरो श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै सख्यै नमोऽस्तु शतपत्रनिकेतनायै पुश्चै नमोऽस्तु पुरुषोत्तमवल्लभा नमोस्तु नालीकनिभाननानै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोस्तु सोमामृतसोदराय नमोस्तु नारायण नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापराय नमोस्तु सा नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालया कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितो यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदा सन्तनोति वचनाङ्गमानसै त्वामुरारि सरसिजनिलये सरोजहस्ते धवळतमां सुगगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीदम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गिं प्रातर्नमामि जगतां जननीम शेषा लोकाधिनाथ गृहिणीमृताब्धिपुत्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकया माम किञ्चना प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमोभिरन्वहन् त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितम् त्रिसन्ध्यं यः पटे नित्यं स कुबेरसमो